ॐ कुबेरो धनद श्रीदः राजराजो धनेश्वरः धनलक्ष्मीप्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः धान्यलक्ष्मीसमाराध्यो धैर्यलक्ष्मीविराजितः दयारूपो धर्मबुद्धिधर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनाशक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतो मुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरता सौम्यः सर्वबाधानिवारकः सुप्रीता सुलभा सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षाद् विभवः श्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोऽर्चनसम्प्रीतः स्मृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभासुभगा शुद्धो शङ्कराराधनप्रियः शान्ताशुद्धगुणोपेतः शाश्वताशुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरा श्रीमान् परं ज्योतिपरात्परः शमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्ना तरुणादित्यसन्निभः दान्ता सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम् श्रीकुबेरस्तोत्रं सम्पूर्णम्।